ओं नमः प्रणवार्ताय शुद्धज्ञानैकरूपिणे निर्मलाय प्रशांताय दक्षिणामूर्तये नमः। श्री सद्गुरु चरणारविंदाभ्यां नमः। नमांसि। मम नाम चापाटि षण्मुख जानकी रमणः। अहम् आंध्रदेशीयः। तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालये प्राक्शास्त्री कक्षातः आरभ्य व्याकरणे आचार्यपर्यन्तं समधीत्य शिक्षाशास्त्री इत्युपाधि च प्राप्नुवम्। सम्प्रति अस्मिन्नेव विश्वविद्यालये JRF परिसमाप्य SRF सम्प्राप्य व्याकरणशास्त्रे डॉक्टर कनपाल कुमार महोदयस्य मार्गदर्शने विद्यावारिधिं कुर्वन् अस्मि। मम शोधविषयस्तावत् वैयाकरण सिद्धांत कौमुदी व्याख्यायाः श्री लक्ष्मी नृसिंह प्रणीतायाः विलास व्याख्यायाः समासतद्धित प्रकरणयोः सम्पादनमध्ययनं च इति। मम मातृकाशास्त्राध्ययने तथैव अनुवादे महती रुचिरस्तीति हेतोः मया शोधविषयोऽपि मातृकासम्बद्धः स्वीकृतः। मया तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयात् डिप्लोमा इन मैन्युस्क्रिप्टालजी एंड पैलियोग्राफी, सर्टिफिकेट कोर्स इन ट्रांसलेशन, डिप्लोमा कोर्स इन ट्रांसलेशन कृतम्। सम्प्रति बेंगळूरु नगरस्थ कर्नाटक संस्कृत विश्वविद्यालयात् PG डिप्लोमा इन मैन्युस्क्रिप्टालजी क्रियमाणमस्ति। संस्कृत जगति सुप्रसिद्धानां लक्ष्मीताताचार्याणां स्नुषायाः विद्याश्री महाभागायाः मार्गदर्शने अहं मासद्वयात्मकं IKS इंटर्नशिप कृतवान्। तत्र मम विषयः A descriptive catalogue of 100 manuscripts available in National Sanskrit University Tirupati इति। ततः परं मया मनभाषा IKS प्रोजेक्ट इत्यत्र षण्मासां यावत् अध्यापकानां पाठनार्थं स्लाइड्स् विनिर्मितम्। दशवर्षाण्यारभ्य ग्रन्थानां प्रकाशनविषये व्यापृतः तत्सम्बद्धतया टङ्कणकर्म क्रियमाणं वर्तते। तेषु नागेशभट्टविरचित वैयाकरण सिद्धांत लघुमंजूषायाः महामहोपाध्यायानां व्याकरणवागीशानां पेरि सूर्यनारायण शास्त्रिणां नागेश भावप्रकाश व्याख्यायाः तेषां शिष्योत्तमस्य आचार्यस्य जानमद्य रामकृष्ण महोदयस्य संपादने राष्ट्रीय संस्कृत विश्वविद्यालयेन प्रकाशितः अन्यतमः उद्ग्रन्थः वर्तते। तथा जानमद्य रामकृष्ण महोदयानामेव पाणिनीय धातुपर्यायकोशः इत्याख्यस्य ग्रन्थस्य प्रथम द्वितीय भागयोरपि तेलुगु कन्नड पदानां टङ्कणं कृतम्। तथा पाणिनीय दिशा दशोपनिषदां शाङ्करभाष्यस्थ पदानां साधुत्व परिशीलनम् इत्यस्य तैरेव विरचितस्य ग्रन्थान्तरस्य टङ्कणं कृतम्। सम्प्रति भट्टोजी दीक्षित विरचित वैयाकरण सिद्धांत कौमुद्याः जानमद्य रामकृष्णवर्यैरेव विरचितायाः श्री गुरुकृपाभिधायाः आंध्रव्याख्यायाः टङ्कणकार्यं कृतम्। अधुना आदितः कारकप्रकरणान्तः प्रथमो भागः परिसमाप्तः। एवं श्री गुरुकृपा इत्यभिधानेनैव कन्नडव्याख्यानस्य टङ्कणकार्यमपि प्रारब्धं वर्तते। इत्थमेव अस्माकं विश्वविद्यालयेन प्रकाशितस्य डॉक्टर शिवकुमारी महाभागया प्रणीतस्य जानमद्य रामकृष्ण महोदयानां संपादने आविष्कृतस्य व्याकरणशास्त्र प्रवेशिनी इत्याख्यस्य ग्रन्थस्य द्वितीय भागस्य टङ्कणम् अकरवम्। एवं अस्माकं विश्वविद्यालयस्य व्याकरण विभागे सहायकाचार्यत्वेन कार्यं कुर्वाणैः डॉक्टर यशस्वी वर्यैः यास्कमहर्षिः निर्वचन विज्ञानं च इत्याख्यस्य ग्रन्थस्य टङ्कणमकार्षम्। सम्प्रति संस्कृत लेक्सिकोग्राफी इति विषयमुपलक्ष्य किञ्चित् विवृणोमि। लेक्सिकन् इति ग्रीक पदस्य शब्दसमुदायः इति। ग्रफी इत्यस्य अध्ययनशास्त्रम् इत्यर्थः। कोशानाम् अध्ययनशास्त्रम् एव लेक्सिकोग्राफी इत्युच्यते। कुशसंश्लेषणे इत्यस्मात् धातोः घै प्रत्यये कृते कोश इति शब्दः निष्पन्नः। यद्यपि लोके वेदे च कोशशब्दः बहुष्वर्थेषु प्रयुक्तः, यथा दण्डिना स्वग्रन्थे काव्यादर्शे
कोशशब्दस्य धनराशिः इत्यर्थः वर्णितः। एवं स्थिते बहुत्र ग्रन्थेषु अयं शब्दः शब्दराशिः इत्यर्थे प्रयुक्तः दृश्यते। कोशप्रपञ्चः कालभेदमनुसृत्य चतुर्था विभक्तुं शक्यते। यथा वैदिकयुगं, प्राचीनयुगं, मध्ययुगं, अर्वाचीनयुगम् इति। पञ्चमशतकात् पूर्वतनः कालः वैदिकयुगमिति कथ्यते। वैदिकयुगे निघण्टवः आसन्। निघण्टवो नाम वेदसम्बद्धानाम् अर्थानाम् अवबोधकाः शब्दाः। निघण्टुग्रन्थस्य संख्याविषये मतभेदः अस्ति। प्राचीनपरम्परायाः परिशीलनेन निघण्टुग्रन्थाः अनेके आसन् इति ज्ञायते। सम्प्रति एकः एव निघण्टुग्रन्थः समुपलभ्यते। निघण्टुग्रन्थे 1771 शब्दाः सङ्गृहीताः। 5 अध्यायेषु विभक्तोऽयं निघण्टुग्रन्थः। गवादिदेवपत्यन्ताः वैदिकशब्दाः तत्रोक्ताः। आद्यम् अध्यायत्रयं निघण्टुकाण्डमिति प्रोक्तं। चतुर्थाध्यायस्तु नैगमकाण्डम् इत्युच्यते। पञ्चमस्तावत् दैवतकाण्डमिति ज्ञायते। अस्य ग्रन्थस्य विषये यास्केन उच्यते समाम्नायः समाम्नातः स व्याख्यातव्यः छन्दोभ्यः समाहृत्य समाम्नाताः इति। अस्य ग्रन्थस्य यास्कः देवराजयज्वा, क्षीरस्वामी, अनन्ताचार्यः इत्याद्याः व्याख्यातारः सन्ति। 12 निरुक्तकाराः आसन् इति यास्कस्याभिप्रायः। दुर्गाचार्याणां मते 14 निरुक्तकाराः सन्ति। एतेषु यास्ककृतनिरुक्तग्रन्थः सुप्रसिद्धः। अर्थावबोधे पदजातं यत्रोक्तं तन्निरुक्तम् इति सायणाचार्यः। सर्वं नाम धातुजम् इति मतं यास्केन अङ्गीक्रियते। निरुक्ते 12 अध्यायाः सन्ति। नैगमकाण्डे त्रिषु अध्यायेषु विभज्य दैवतकाण्डम् अध्यायषट्के निबद्धम्। दुर्गाचार्यः, स्कन्दस्वामी, बर्बरस्वामी इत्यादयः निरुक्तव्याख्यातारः सन्ति। 5వ शतकादारभ्य 10వ शताब्दिपर्यन्तं प्राचीनयुगमिति कथ्यते। व्याडि, कात्यायन, धन्वन्तरि प्रभृतिभिः बहवः कोशग्रन्थाः विरचिताः। सम्प्रति केचन ग्रन्थाः एव उपलभ्यन्ते। अस्मिन्नेव युगे ऐदम्प्राथम्येन धन्वन्तरिणा आयुर्वेदसम्बद्धः धन्वन्तरिकोशः प्रणीतः। एवमेव अमरसिंहेन प्रणीतः अमरकोशः सुप्रसिद्धः। ग्रन्थोऽयं 3 काण्डैः विभक्तः। स्वर्गकाण्डे 9 वर्गाः, भूम्यादिकाण्डे 10 वर्गाः, सामान्यकाण्डे 5 वर्गाः विलसन्ति। आहत्य 1600 श्लोकाः विद्यन्ते। अमरव्याख्यानानि बहूनि समुपलभ्यन्ते। तेषु व्याख्यानेषु क्षीरस्वामिना विरचिता अमरकोशोद्घाटनटीका, सर्वानन्देन विरचितं टीकासर्वस्वं, भूतिचन्द्रेण विरचिता कामधेनुः, मल्लिनाथसूरिणा विरचितं अमरपदपारिजातं, श्रीहर्षेण विरचितं अमरखण्डनं, बानूजीदीक्षितेन विरचिता सुधाव्याख्या इत्यादयः प्रधानतया समुपलभ्यन्ते। अमरकोशमेव समाश्रित्य नामलिङ्गानुशासने पाणिनीयप्रभावः इत्याख्ये ग्रन्थे जानमद्दि रामकृष्णमहोदय विरचिते सम्पूर्णे अमरकोशे विद्यमानासु पङ्क्तिषु पाणिनीयव्याकरणप्रभावः महता विस्तरेण वर्णितः। समाहृत्यान्यतन्त्राणि इति वदता अमरसिंहेन अन्यतन्त्रशब्देन व्याडि, कात्यायन, धन्वन्तरि प्रभृतिभिः विरचितानां कोशग्रन्थानां ग्रहणं कृतम्। अस्मिन्नेव प्राचीनयुगे शाश्वतेन विरचितः अनेकार्थसमुच्चयः, हलायुधेन विरचिता अभिधानरत्नमाला प्रसिद्ध्यन्ति। 12వ शतकादारभ्य 17వ शतकपर्यन्तं मध्ययुगम् इति कथ्यते। अस्मिन् युगे यादवप्रकाशेन विनिर्मितः वैजयन्तीकोशः, पुरुषोत्तमदेवेन विरचितः त्रिकाण्डशेषः, विश्वप्रकाशः, नाममाला, धरणीकोशः, मेदिनीकोशः इत्यादयः सुप्रसिद्धाः सन्ति। एते कोशाः श्लोकनिबद्धाः सन्ति। प्रायः कोशकण्ठस्थीकरणार्थं सौलभ्याय अनुष्टुप्
छन्दस्येव श्लोकाः भवन्ति। 17 शतकादारभ्य अर्वाचीनयुगमिति वक्तुं शक्यते। अस्मिन् युगे अकारादिक्रमेण शब्दपाठः तत्रैव तेषां च अर्थानाम् उपवर्णनम् इति कोशशैली समारब्धा। इयमेव शैली प्रायः सर्वेष्वपि कोशेषु दृश्यते। H. विल्सन् महोदयेन प्रणीतः संस्कृताङ्ग्लकोशः, राजा राधाकान्तदेवेन प्रणीतः शब्दकल्पद्रुमः, तारानाथ भट्टाचार्यैः प्रणीतं वाचस्पत्यं, मोनियर् विलियम्स् महोदयेन प्रणीतः संस्कृताङ्ग्लकोशः, शिवराम आप्टे महोदयेन प्रणीतः आप्टे कोशः। एवं 1976 तमे वर्षे A.M. घाटके आचार्यैः एन एन्सैक्लोपीडिक डिक्शनरी ऑफ संस्कृत ऑन हिस्टोरिकल प्रिंसिपल्स इति कोशग्रन्थस्य अकारादिक्रमेण रचना समारब्धा। अस्यैव ग्रन्थस्य 2019 तमवर्षपर्यन्तं P.P. जोशी महाभागादिभिः अभिगम्यमानपरधारादि इति शब्दपर्यन्तं 35 भागाः निर्मिताः। इत्थं बहूनां कोशग्रन्थानां परिशीलनेन व्याकरणशास्त्रदृष्ट्या महत् शोधकार्यम् अत्र कर्तव्यमिति भावये। अत एव तत् पूर्वाङ्गत्वेन इदं सर्वमत्र विवृतं। यावत् शीघ्रम् इदं कार्यं समारम्भणीयमिति च संकल्पे। महतां विदुषां शुभाशिषश्च अत्र सम्प्रार्थ्यन्ते।